Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yogaha, Shloka 61 and 62. Tani sarvani samyamya yukta asita matparaha vashehi yasyendriyani tasya prajna pratishtitha dhyayato vishayan pumsaha संगस्तेषु पजायते संगात् संजायते कामः कामात् क्रोधोऽपि जायते तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्तेषूपजायते संगात् संजायते कामः कामात् क्रोधोऽपि जायते हरिः ओम्।